गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः। श्रीरामकृष्णः मास्टरम् अद्य महान् आनन्दः लब्धः। भगवतः नामगुणकीर्तनं कियन्तम् आनन्दं जनयति खलु मास्टरः? आम्, सत्यम्। ज्ञानासक्तमहिमचरणः अद्य भगवन्नामसङ्कीर्तने भागं स्वीकृत्य नृत्यमपि कृतवान्। अतः परमहंसस्य महान् आनन्दः जातः अस्ति। इदानीं प्रदोषः भवितुमस्ति। बहवः भक्ताः परमहंसाय प्रणामं कृत्वा प्रस्थानं कुर्वन्तः सन्ति। परमहंसस्य प्रकोष्ठे दीपधूपज्वालनं कृतं। किञ्चित् काले चन्द्रोदयः भूत्वा चन्द्रिकाप्रसारः सर्वत्र अभवत्। भगवती ध्याने रतः परमहंसः स्वमञ्चे उपविष्टवान् अस्ति। तदा तदा भगवत्याः नामजपं कुर्वन् अस्ति। अधरसेनः स्थण्डिले उपविष्टवान् अस्ति। मास्टरनिरञ्जनौ अपि तत्र उपविष्टौ स्तः। इदानीं परमहंसः अधरसेनेन साकं संलपन्नस्ति। श्रीरामकृष्णः, त्वया कार्यं प्राप्तं वा? डेप्यूटी मैजिस्ट्रेटः अधरसेनः 300 रूप्यकाणां मासिकवेतनं प्राप्नुवन्नस्ति। इदानीं कलकत्ता मुनिसिपालिटेः उपाध्यक्षस्थानाय अभ्यर्थनापत्रं समर्पितवानस्ति। अस्य कार्यस्य 1000 रूप्यकाणां मासिकवेतनं तां पदवीं लब्धुं सः महामनुष्यान् मिलित्वा आगतवानस्ति। श्रीरामकृष्णः मास्टरनिरञ्जनौ, हाजरा मां भवान् अधरसेनस्य कृते। अधरसेनः तत् कार्यं प्राप्नोतु इति भगवतीं प्रार्थयतु इति उक्तवान्। अधरसेनः अपि स्वस्य कार्यस्य प्राप्त्यर्थं भगवतीं तथा प्रार्थयितुं माम् उक्तवानासीत्। अहं भगवतीं प्रार्थितवान्, हे मातः, तव इच्छा अस्ति चेत् सः तत्कार्यं प्राप्नोतु इति। किन्तु तत् प्रार्थनासमनन्तरमेव तां निवेदितवान्, मातः, तदीया
कीदृशी हीनबुद्धिः ज्ञानभक्त्यर्थं प्रार्थनामकुर्वन् ईदृशेभ्यः अल्पवस्तुभ्यः प्रार्थनां कुर्वन्नस्ति किल इति। अधरसेनं किमर्थं त्वं नीचबुद्धीनां समीपे गतवान्? अत्र आगत्य सर्वमपि एतावत् दृष्टवानसि, एतावत् श्रुतवानसि, तथापि एवं कुर्वन्नसि। आरात्रि रामायणं श्रुत्वा प्रातः उत्थाय रामसीतयोः सम्बन्धः कः इति प्रश्नः क्रियते इव अस्ति एतत्। अधरसेनः सम्यक् कुटुम्बनिर्वहणार्थम् एवं मया कृतम्।